ओम मुनित्रयं नमस्कृत्य उक्तैः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अजन्तपुल्लिङ्गप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 12 पाठः गतपाठः प्रवृत्तः। तस्मिन् 12 पाठे वयं यद्यत् पठितवन्तः तद् एकवारं स्मरामः। तत्र सर्वादौ तावत् अतो गुणे इति सूत्रमादाय अस्माकं विशिष्टः विचारः कश्चन प्रवृत्तः। तत्र विगतपाठे अपदान्तात् अकारात् गुणे परतः पररूपमेकादेशः स्यात् इति कश्चन अर्थः अतो गुणे इत्यस्य सूत्रस्य अस्माभिः दृष्टः। ततः राम अस् अर्थात् प्रथमाविभक्तेः बहुवचने राम अस् इत्यवस्थायाम् अतो गुणे इत्यस्य प्राप्तिः तत्र शङ्क्यते। एवं खलु? तत्र अतो गुणे इत्यस्य प्रवृत्तिः न भवतु, परन्तु प्रथमयोः पूर्वसवर्णः इति पूर्वसवर्णदीर्घेण एव तत्र व्यवस्था भवतु इति तत्र अस्माभिः दृष्टं यत् अतो गुणे इति पुरस्तादपवादाः अनन्तरान् विधीन् बाधन्ते न तु उत्तरान् इति न्यायेन अकस्सवर्णे दीर्घः इति शास्त्रमेव प्रबाध्य प्रवर्तते। प्रथमयोः पूर्वसवर्णः इति शास्त्रं प्रबाध्य तु न प्रवर्तते। सम्यक्। अतः अत्र रामास् सस्यऋतुविसर्गति रामाः इति रूपं तत्र सिद्धं भवति बहुत्वे। तदनन्तरं तत्र एकवचनं सम्बुद्धिः नाम सम्बोधने वयं प्रविष्टाः। तत्र एकवचनसम्बुद्धिः इत्यनेन प्रत्ययस्य सम्बुद्धिः इति नामकरणम् अस्माभिः कृतम् एकवचनं सम्बुद्धिः इत्यनेन सूत्रेण। ततः तत्र एङ्घ्रस्वात् सम्बुद्धेः इति सूत्रान्तरमपि अस्माभिः पठितं, येन राम इत्यस्मात् परतः सुप्रत्ययस्य यः स इति अवशिष्टः भवति हल्, तस्य हलः लोपः क्रियते, राम इत्येव अवशिष्यते इति तत्र अस्माभिः दृष्टम्। ततश्च तत्र केचन विशिष्टाः विचाराः अस्माभिः क्रियमाणाः आसन्। तत्र नाम सूत्रार्थः अस्माभिः दृष्टः। एङन्तात् ह्रस्वान्तात् च अङ्गात् हल्लुप्यते इत्येवं रीत्या। तर्हि तत्र अङ्गाधिकारे इदं सूत्रं न पठितं भवति। अङ्गाधिकारः अष्टाध्याय्यां क्व अस्ति इति अस्माभिः पूर्वं चर्चितमेव। अङ्गाधिकारे इदं सूत्रं न पठितं भवति इति कृत्वा कथं तत्र ह्रस्वात् अङ्गात् एङन्तात् अङ्गात् अथवा एङन्तात् अङ्गात् ह्रस्वात् अङ्गात् इति उच्यते। एवं खलु? तर्हि तत्र उक्तं यत्
तत्र सम्बुद्धिः नाम का कश्चन प्रत्ययः खलु। कः सुप्रत्ययः, तस्य खलु सम्बुद्धिसंज्ञा विधीयते। तस्य विधानं कस्मात् भवति नाम कीदृश्याः प्रकृतेः भवति इति चेत् प्रातिपदिकात् भवति। प्रातिपदिकं किं भवति, अङ्गमेव खलु भवति। यस्मात् प्रत्ययविधिस्तदादिप्रत्यये अङ्गम् अग्रे पठिष्यते अस्माभिः। तदङ्गमेव खलु भवति। अङ्गं यदि तद्भवति तर्हि तत्र सम्बुद्ध्या एव तत्र अङ्गार्थलाभः अथवा अङ्गस्य तत्र सम्प्राप्तिः भवति, अङ्गार्थस्य सम्प्राप्तिः भवति अथवा अङ्गं तत्र लब्धं भवति। अङ्गाधिकारे इदं सूत्रं न पठितं चेदपि अङ्गं यद्भवति तस्मात् विहितः अयं प्रत्ययः, अतः अङ्गस्य प्रकृते अर्थः आक्षेपात् लभ्यते इति। आक्षेपो नाम प्रकृते सः विषयः साक्षात् नोक्तः, परन्तु कस्यचित् पदान्तरस्य निवेशेन युक्त्या सः अर्थः अत्र प्राप्तः भवति। एवं खलु। तदेव व्याख्यात्रा गतपाठस्य अन्ते यदुक्तं तद् सा पङ्क्तिः पुनः पठ्यते। किमुक्तं तत्र, सम्बुद्धेः प्रत्ययत्वात् तत्प्रकृतेः अङ्गत्वम् अर्थाल्लब्धम् इति। ततः पूर्वं प्राक्तनपङ्क्तौ तत्र किमुक्तम् इति चेत्, ननु एङ् इति अङ्गाधिकारस्थत्वाभावात् कथम् अङ्गस्य विशेष्यत्वलाभः, तस्य वा किं प्रयोजनम्। ततः एङो ह्रस्वाच्चापरं सम्बुद्ध्यवयवभूतं हल्लुप्यते इत्येव अस्तु। नाम एतावानेव तत्र सूत्रार्थो भवतु। अतः एव तत्र मूलेऽपि उक्तं सम्बुद्ध्याक्षिप्तस्य, नाम सम्बुद्ध्या आक्षिप्तस्य अङ्गस्य, नाम सम्बुद्ध्या तत्र अङ्गाक्षेपः भवति। आक्षेपो नाम प्रकृते अङ्गस्य उपलब्धिः भवति। यद्यपि सः साक्षात् प्रकृते नोक्तः न पठितः चेदपि युक्त्या यदि लभ्यमानः वर्तते तर्हि तस्य आक्षेपात् लाभः इत्युच्यते। नाम सम्बुद्ध्या सः आक्षिप्यते, सम्बुद्ध्या तद् प्रकृते आनीयते, प्रकृते अस्माकं कृते बोध्यते इति तत्र विशिष्टः कश्चन अर्थः अङ्गस्य अत्र लभ्यते। सम्यक्। एतञ्च विषयं वयं यदि इतोपि अन्तः प्रविश्य शास्त्रस्य सम्यक्तया ज्ञातुम् इच्छामः तर्हि किञ्चित् यस्मात् प्रत्ययविधिस्तदादिप्रत्ययङ्गमिति सूत्रं किञ्चित् दृष्ट्वा आगन्तव्यं। यद्यपि तत्सूत्रम् अस्माभिः अत्रैव प्रकरणे पठनीयम् अस्ति अग्रे इत्यपि उक्तमेव वर्तते। समीचीनं भवतु। तर्हि प्रकृते तत्र एवं रीत्या अङ्गार्थः लभ्यते भोः इति उक्तम्। एतावांश्च विषयः अस्माभिः गतपाठे पठितः। एवञ्च अयं 12 पाठः आसीत्। अधुना तावत् अस्य अजन्तपुल्लिङ्गप्रकरणस्य 13 पाठः भवति आरब्धः। 13 पाठस्य आरम्भः क्रियते। तत्र अग्रे किं कथयति तत् पश्यन्तु व्याख्याता। तस्य च, तस्य कस्य, अङ्गस्य इत्यर्थः। अङ्गमिति खलु लब्धं वर्तते आक्षेपात्, वा न वा। एङा ह्रस्वेन च विशेषितत्वात् तदन्तविधौ एङन्तात् ह्रस्वान्तात् च परं हल्लुप्यते इत्यर्थलाभात् इह लोपो नेत्यर्थः। अस्तु,
हल्लुप्यते इत्यतः अग्रे पङ्क्तिं वयं पश्चात् द्रक्ष्यामः। अर्थात् इत्यर्थलाभात् इति अस्ति खलु पङ्क्तेः मध्ये, ततः अग्रे पङ्क्तिं पश्चात् पश्यामः। एतावत्पर्यन्तमेव पश्यन्तु किं ततः च एङा ह्रस्वत्वेन च विशेषितत्वात् इति। नाम सु इति प्रत्ययेन या प्रकृतिः आक्षिप्ता यस्याः च अङ्गम् इति नाम भवति, यच्च यस्मात् प्रत्ययविधिस्तदादिप्रत्ययङ्गम् इत्यनेन अग्रे वक्ष्यते। यतोहि प्रत्ययः यस्मात् विधीयते तस्य अङ्गम् इति नाम भवति। सम्बुद्धिसंज्ञकः सु इति प्रत्ययोऽपि अङ्गम् इत्यस्मादेव तत्र विधीयते। सम्यक् तत्र अङ्गम् इत्यस्मादेव सुप्रत्ययोऽपि विधीयते इति कृत्वा तत्र इदं यद् अङ्गम् अत्र अस्माकं सविधे लब्धं वर्तते तस्य तत्र विशेषणद्वयं सूत्रे सम्बध्यते। एकं तु किम् एङ् अपि च ह्रस्वः। एङा विशेष्यते किम् इदम् अङ्गम्, अर्थात् एङ् एकं विशेषणं भवति, विशेष्यं तु अङ्गम् अस्ति एव। ह्रस्वः अपरं विशेषणं भवति, तस्यापि विशेष्यं तु अङ्गम् एव भवति। सम्यक्। अतः तदेव कथयति व्याख्याता तस्य च एङा, तस्य नाम कस्य, सम्बुद्ध्या क्षिप्तस्य अङ्गस्य, तस्य सम्बुद्ध्या यस्य अर्थः लब्धः वर्तते अङ्गस्य, तद् अङ्गम् एङा ह्रस्वेन च विशेषितत्वात्, नाम एङा सह अपि विशेष्यते, ह्रस्वेन सह अपि विशेष्यते। अर्थात् एकत्र एङ् विशेषणं भवति, अङ्गं विशेष्यं भवति। ह्रस्वः विशेषणं भवति, अङ्गं विशेष्यं भवति। एवं खलु विशेषितत्वात् तदन्तविधुः। विशेषविशेषणभावः यदा लब्धः तदा तदन्तविधिः प्राप्नोति। तदन्तविधिः प्राप्नोति केन, येन विधिस्तदन्तस्य। अतः अर्थः लभ्यते कः, एङन्तात् ह्रस्वान्तात् च अङ्गात् इति। पञ्चमी अस्ति, अतः परम् इति तु आगच्छत्येव तस्मादित्युत्तरस्य इत्यनेन। एङन्तात् ह्रस्वान्तात् इति अतः अर्थः आगच्छति। अङ्गात् इति चापि अत एव तत्र लभ्यते। अङ्गात् परं हल्लुप्यते इति अर्थः एवं रीत्या लभ्यते। तदेव अग्रे कथयति। इदानीम् अग्रिमेण प्रसङ्गेन सह योजयन् अस्ति। किं कथयति, हल्लुप्यते इत्यर्थलाभात्, नाम एतादृशस्य अर्थस्य सम्प्राप्त्या इह लोपो न इत्यर्थः, नाम प्रकृते लोपो न भवति इत्यर्थः उच्यते। इह नाम क्व, हे राम इत्यत्र तु अस्माभिः लोपः कृतः, राम सु स इत्यस्य लोपः भवति। हे राम इति रूपं यद्यपि मूले अग्रे आगमिष्यति, अपि च हे हरे, हे विष्णु इत्यत्रापि हरे इत्यत्र एङ् अस्ति ए, विष्णु इत्यत्र एङ् अस्ति ओ, तस्मात् परतः सम्बुद्धेः हल्भूतः यः स इति तस्य लोपः भवति इति इमानि रूपाणि अग्रे साधयिष्यन्ते। सारल्यदृष्ट्या पूर्वमेव हे राम इति साधयित्वा गतपाठे भवतां सविधे प्रदर्शितः अपि, परन्तु इदानीम् अत्र विशिष्टः विचारः कः आरभ्यमाणः वर्तते, तदर्थं सर्वम् अपि सिद्धान्तम् अत्रत्यं यदि वयं बुद्धौ स्थापयामः तर्हि तत्र सौकर्यं किञ्चन नूनमेव स्यादस्माकं। समीचीनं भवतु। ततः अग्रे किमुच्यते, इत्यर्थलाभात् इह लोपो न स्यात्। इह अर्थात् अत्र लोपः न भवेत्। अत्र नाम क्व, रामस् इत्यत्र वा
तथा न, तत्र तु लोपः अपेक्षितः कृतोऽपि। तर्हि इह शब्देन किम् अत्र विवक्षितं कथयति, इह इत्यस्य विशेष्यमाः हे कतरत् इति। अस्तु, ततः पूर्वं मूलपङ्क्तिं पश्यन्तु, तस्याः अर्थः अवगतो वा इति चिन्तयन्तु। किमुक्तं, सम्बुद्ध्याक्षिप्तस्य अङ्गस्य एङ् ह्रस्वाभ्यां विशेषणात् नेह इति। नाम सम्बुद्ध्या लभ्यते यः अर्थ इति, अङ्ग इति यः अर्थः अथवा अङ्गार्थः सम्बुद्ध्या यः लभ्यते सः तदङ्गम् एङ् इत्यस्य अपि च ह्रस्व इत्यस्य विशेषणभूतं भवति। अतः एव सूत्रार्थः एवं रीत्या लब्धः वर्तते। कथम्, एङन्तात् ह्रस्वान्तात् च अङ्गात् परतः विद्यमानः हल् लुप्तः भवति इति। सम्यक्। तर्हि इदानीम् एङन्तं ह्रस्वान्तं च अपेक्षितं, ततः परतः सु इत्यस्य लोपः भवति। परन्तु तद् एङन्तं ह्रस्वान्तं च किम् अपेक्षितम्, अङ्गम् अपेक्षितम् इति बुद्धौ स्थापनीयम्। अङ्गञ्च किं भवति, यस्मात् प्रत्ययः विधीयते तदङ्गं भवति। सम्यक्। तदेव व्याख्यात्रा किमुक्तम्, इह लोपो न स्यात्। नाम इह नाम इह क्व लोपः न स्यात् इति चेत् तत्र कथयति हे कतरत् इति। इह इत्यस्य विशेष्यमाः इति। नाम मूलपङ्क्तौ विशेषणान्नेह नाम एङन्तात् ह्रस्वान्तात् इत्येवं रीत्या यदा सूत्रार्थः क्रियते, एङन्तात् ह्रस्वान्तात् अङ्गात् इत्येवं यदा सूत्रार्थः क्रियते, तदा इह न अत्र न, अत्र नाम अत्र नाम क्व इति तु पश्चात् द्रक्ष्यामः। परन्तु न किन्न इति चेत् हलः लोपः न इति। एवं खलु। तर्हि हलः लोपः न, क्व न, इह नाम क्व इति चेत् तदेव व्याख्याता स्पष्टीकरोति। इह इत्यस्य विशेष्यमाः, नाम इह इति यद् विशेषणं प्रयुक्तम्, इह नाम क्व इति तस्य विशेष्यमाः किं, हे कतरत् कुलेति, नाम हे कतरत् कुलेति इति प्रयोगे। समीचीनं। नाम हे कतरत् कुल इत्यस्मिन् प्रयोगे तत्र यः तकारः वर्तते तस्य तकारस्य न भवति, किं न भवति, लोपः न भवति। समीचीनं। तर्हि इदानीं हे कतरत् कुल इत्यत्र अस्ति अस्माकं विचारः। अत्र तं विचारं प्रति मन्दं मन्दं व्याख्याता अस्मान् प्रवेशयन्नस्ति अग्रे। तदर्थम् अस्माभिः कतरत् इत्यस्य रूपसिद्धिः अवगन्तव्या। वयं जानीमः कतरः इति रूपं पुल्लिङ्गे भवति, कतरा इति प्रयोगः स्त्रीलिङ्गे भवति, कतरत् इति च प्रयोगः तत्र नपुंसकलिङ्गे भवति। द्वयोः मध्ये एकस्य कस्यचित् निर्धारणं यदि अस्माभिः कर्तव्यं भवति, तदा कतरत् इति प्रयोगः तत्र क्रियते नपुंसकलिङ्गे। समीचीनं। तर्हि तत्र अग्रे कथयति, कतरशब्दस्य नपुंसकत्वस्फोरणाय कुलशब्दः, नाम हे कतरत् कुल इति इदं सम्बोधनयुक्तम् एव वाक्यं वर्तते। इदं किं, हे कतरत् कुलं, हे कतरत् कुल इति। तत्र कुल इति शब्दः विशेष्यत्वेन स्वीकृतः वर्तते, कतर इति शब्दस्तु विशेषणत्वेन स्वीकृतः वर्तते। तस्य सम्बोधने अयं प्रयोगः वर्तते। समीचीनं। तर्हि कतरत् शब्दः प्रकृते नपुंसकलिङ्गे वर्तते इति नपुंसकलिङ्गस्य स्पष्टतया बोधः, निर्भ्रमः बोधः भवतु एतदर्थं तत्र कुलशब्दः पठितः। तदेव व्याख्याता कथयन्नस्ति, कतरशब्दस्य नपुंसकत्वस्फोरणाय कुलशब्दः इति। ततः कथयति, कतरशब्दान् नपुंसकात् सम्बुद्धिः सुः। एवं खलु।
नपुंसकलिङ्गेपि मूलशब्दस्तु कः? कतर इत्येव। तस्मात् कतर इति शब्दात् कीदृशात्? नपुंसकलिङ्गात्, नाम नपुंसकलिङ्गविवक्षायां नपुंसकलिङ्गात् कतर इति शब्दात् सम्बुद्धिः सुः, अर्थात् सम्बुद्धिसंज्ञकः सुप्रत्ययः भवति इति। सम्यक्। का स्थितिः? कतर सु इति। तदनन्तरं पश्यन्तु किं अग्रे काचित् प्रक्रिया अस्ति अत्र। कतरत् शब्दस्य समग्रा रूपसिद्धिः अत्र सम्यक्तया ज्ञातव्या स्यात्। ततः परम् अत्र कः विचारः विवक्षितः वर्तते इत्यस्य स्पष्टता भविष्यति। यद्यपि मूले यद् वक्तव्यं तद् उक्तवान् ग्रन्थकारः, परन्तु तस्य अवगमनम् अपेक्षितं खलु। तच्च अग्रिमेण विवरणेन तद् अवगमनम् अस्माकं भवति। किं कथयति? अद्दतरादिभ्यः पञ्चभ्यः इति तस्य अद् आदेशः इति। तत्र अद्दतरादिभ्यः पञ्चभ्यः इत्यनेन सूत्रेण तस्य नाम कस्य? सम्बुद्धिसंज्ञकः यः सुप्रत्ययः वर्तते तस्य स्थाने अद् इति आदेशः भवति। का स्थितिः जायते? कतर अद् एवं खलु। स च आदेशः डित् अस्ति, तस्य अद् इति अवशिष्यते। कतर अद् इति खलु। अग्रे उच्यते डकारः इत्। तदेव डकारस्य इति संज्ञा भवति, तस्य लोपः भवति। किम्? अद् इत्येव अवशिष्यते। कतर अद् इति। अग्रे कथयति डित्वसामर्थ्यात् अभत्वेपि टेः इति रेफात् अकारस्य लोपः इति। एवं खलु। तत्र अस्य स्थाने अद् इति आदेशः, सु इत्यस्य स्थाने अद् इति आदेशः कृतः। इदानीं पश्यन्तु, इदं यत् सूत्रं वर्तते किम्? अद्दतरादिभ्यः पञ्चभ्यः, एतद् अष्टाध्याय्यां सप्तमाध्यायस्य प्रथमपादस्य 25तमं सूत्रं भवति। एवं खलु। स्वादिषु अयं नान्तर्भवति। अतः अस्मिन् परतः पूर्वं विद्यमानस्य भसंज्ञा अपि न भवति। भसंज्ञा कुतः अत्र उच्यते चेत् टेः इत्यनेन टेर् लोपः यथा स्यात् तदर्थं। तत्सर्वं वयम् अग्रे अवगमिष्यामः यदा यचिभं टेः इत्यादीनि सूत्राणि अस्माभिः पठिष्यन्ते। ततः परमेव अत्र स्पष्टता भविष्यति। अतः तत्र अद् इत्यत्र डित्करणं कृतं। डित्करणं किमर्थं कृतं? किं प्रयोजनं तत्र? डितिपरतः भस्येव खलु टेर् लोपः स्यात्। तर्हि डित्करणं व्यर्थं सद् अत्र ज्ञापयति यत् अभस्यापि टेर् लोपः भवति इति कश्चन न्यायः अस्ति। अग्रे पठिष्यते, अग्रे ज्ञास्यते। यदि भवन्तः प्रथमतया एतं न्यायं शृण्वन्तः सन्ति, कं न्यायं? डित्वसामर्थ्यात् अभस्यापि टेर् लोपः इति, तर्हि अत्र विशेषेण बुद्धिः अथवा अतीव सूक्ष्मा बुद्धिः सद्यः कर्तव्या इत्यपि नास्ति। तर्हि भवन्तः, परन्तु एतावत्तु भवन्तः अवगन्तुं शक्नुवन्ति एव यत् डित्वसामर्थ्यात् अभत्वे अपि टेः इति रेफात् अकारस्य लोपः खलु। नाम कतर अद् इत्यवस्थायाम्, अद् कस्य स्थाने विहितः वर्तते? सुप्रत्ययस्य स्थाने। कतर अद् इत्यवस्थायां कतर इत्यत्र यः टिभागः रेफोत्तरवर्ती अ यः वर्तते तस्य अकारस्य लोपः अत्र भवति। का स्थितिः जायते? कतर अद्, रेफात् परतः विद्यमानः अकारः लुप्तः। कतर अद्, एवं खलु। मेलनेन किं सम्पन्नं? कतरद् इति। अग्रे वावसाने इति चर्त्वं, वावसाने इत्यनेन तत्र चर्त्वं क्रियते। अग्रे सूत्रं पठिष्यते। अर्थात् चर्त्वानन्तरं तत्र एकस्मिन् पक्षे दकारस्य तकारत्वेन श्रवणं भवति, एकस्मिन् पक्षे सः दकारः तथैव तिष्ठति। अतः हे कतरत्, हे कतरद् इति रूपद्वयमत्र लभ्यते। कतरत् इति कुल इति परतः यदा भवति तदा तु कतरत् इत्येव श्रूयते। समीचीनम्। एतावता
हे कतरत् इत्यत्र विद्यमानस्य कतरत्, हे कतरत् कुल इति वाक्ये विद्यमानस्य कतरत् इत्यस्य पदस्य रूपसिद्धिः अस्माभिः ज्ञाता। समीचीनम्। ततः अग्रे किं कथयति? यदि एङ् ह्रस्वात् इत्यत्र अङ्गस्य विशेष्यत्वं न स्यात्, इदानीमत्र अतीव अवधानेन श्रोतव्यस्य अपेक्षा वर्तते। यदि एङ् ह्रस्वात् इत्यत्र, नाम एङ् ह्रस्वात् सम्बुद्धेः इत्यत्र अङ्गस्य एङ् ह्रस्वात् किं कथयति? एङ् ह्रस्वात् इत्यत्र सत्यम् अङ्गस्य विशेष्यत्वं न स्यात्, एवं खलु? यथा अर्थात् एङन्तात् ह्रस्वान्तात् च अङ्गात् इति यथा उक्तं वर्तते, तथा यदि वयं न वदेम तर्हि कथयति? तदा कतरदित्यत्र, कतरद् इत्यस्मिन् प्रयोगे तकारस्य हलः ह्रस्वात् अकारात् परत्वात् सम्बुद्ध्यवयवत्वाच्च लोपः प्रसज्येत इति। तकारस्य हलः ह्रस्वादकारात् परत्वात्, नाम यः तकारः यः वर्तते सः हलः, नाम तकारस्य हलः, नाम अत्र तकारः यः हल्रूपः वर्तते कतरत् इत्यत्र ह्रस्वाकारात् परत्वात्, सः ह्रस्वात् अकारात् परतः अस्ति एव खलु। रेफात् परतः अकारः वर्तते, तस्मात् परतः अयं तकारः लब्धः वर्तते, तदेव टीलोपः कृतः, तदनन्तरम् अत् तस्मिन्नेव आगत्य मिलितः, एवं खलु। ह्रस्वात् अकारात् परत्वात् सम्बुद्ध्यवयवत्वाच्च, अपि च सम्बुद्धेः अवयवरूपः अपि सः वर्तते एव खलु। कः? त इति। कथं सम्बुद्धेः अवयवरूपः वर्तते? यतः सुप्रत्ययः आसीत्, तस्य सुप्रत्ययस्य स्थाने एव अयम् अद्डादेशः कृतः वर्तते, अतः सम्बुद्धिधर्मः स्थानिवद्भावेन अस्मिन् अद् इत्यस्मिन्नपि अदृड् इत्यस्मिन्नपि वर्तते एव, यस्य अद् इति अवशिष्टं, यस्माच्च अत् इति लब्धम्, एवं खलु। सम्बुद्ध्यवयवत्वाच्च लोपः प्रसज्येत, नाम तस्य लोपः स्यात्। तदा हे कतरत् कुल इति रूपं न स्यात्, हे कतरकुल इति अनिष्टः प्रयोगः स्यात्। परन्तु सम्बोधने अपि हे कतरत् कुल इत्येव अपेक्षितम्, एवं खलु। तदिदं कदा जायेत सर्वम्? यदि एङ् ह्रस्वात् इत्यत्र अङ्गस्य विशेष्यत्वं, नाम एङन्तात् ह्रस्वान्तात् अङ्गात् इति यदि न कथयामः, तदा एषा सर्वापि अव्यवस्था जायते। सम्यक्। तर्हि अङ्गात् इति उक्ते सति कथम् एषा अव्यवस्था न जायेत, तदपि खलु ज्ञातव्यम्। अतः अग्रे कथयति अङ्गस्य विशेष्यत्वे तु न दोषः इति। नाम अङ्गस्य विशेष्यत्वेन यदा स्वीक्रियते तदा तु दोषो न भवति, वा न वा? अङ्गस्य विशेष्यत्वेन यदा वयम् एतं किं नाम अङ्गस्य विशेष्यत्वे तु नाम अङ्गं यदा विशेष्यत्वेन स्वीक्रियते, विशेषणं किम्? एङ्, अपि च ह्रस्वः, अपि एङन्तात् ह्रस्वान्तात् इति यदा वयं कथयामः तदा तु दोषो न भवति इति। कथं दोषो न भवति? तदपि अग्रे उच्यमानं वर्तते। कथयति अत्र हि टिलोपानन्तरं, नाम टीलोपात् परं प्रकृते कतिर् इति रेफान्तम् अङ्गं। का स्थितिः आसीत्? कतर अद्, कतर अद्, ततः खलु अस्माभिः डित्वसामर्थ्यादभस्यापि टेर्लोपः इत्यनेन टेः लोपः कृतः, वा न वा? टिभागः तत्र कः? अ, तस्य लोपः कृतः। तर्हि तस्य लोपानन्तरम् अङ्गं किम् अवशिष्टं? कतर् इति रेफान्तम् अङ्गम् अवशिष्टं टिलोपात् परं, न तु अदन्तम् अङ्गम् अधुना वर्तते, एवं खलु। तदेव कथयति अत्र हि टिलोपानन्तरं कतर् इति रेफान्तम् अङ्गम्। अधुना टिलोपात् परं कतर् इति रेफान्तम् अङ्गम् अस्ति। कथयति
तत्तु न ह्रस्वान्तं, तद् ह्रस्वान्तं नास्ति। एवं खलु। इदानीं रेफान्तम् अङ्गं वर्तते, ततः परतः सम्बुद्धिः वर्तते का अद् इति, वा न वा? सा सम्बुद्धिः अर्थात् अद् कतृ इति रेफान्ते आगत्य यदा युक्ता तदा कतरद् इति साधितं, विकल्पचर्तवेन कतरत् इत्यपि साधितं, वा न वा? अतः प्रकृते रेफान्तम् अङ्गं वर्तते टेः लोपात् परं, ह्रस्वान्तं नास्ति। कथयति यत्तु ह्रस्वान्तं तन्नाङ्गम् इत्यपि अवगन्तव्यं। समग्रापि स्थितिः यदि पुस्तिकायाम् अस्य रूपसिद्धिः यदि लिखिता स्यात् तदा स्पष्टता भवति। कतरद् इत्यत्र यत् ह्रस्वान्तं दृश्यते, दकारात् पूर्वम् अकारः खलु दृश्यते, तन्नाङ्गम् इति कथयति। तत्तु अङ्गं नास्ति खलु। कतर इत्यस्मात् तत्र विद्यमानस्य कतर इत्यस्मात् अद् तत्र विद्यमानात् कतर इत्यत्र यः अकारः वर्तते तस्मात् तु अस्माभिः सुप्रत्ययः न विहितः वर्तते। तत्र यः अधुना अकारः श्रूयमाणः वर्तते कतरद् इत्यत्र, रेफात् परतः विद्यमानः यः अकारः श्रूयमाणः वर्तते तत्तु अङ्गस्य अकारः नास्ति खलु। सः तु अद्डादेशेन लब्धः अकारः वर्तते। अङ्गस्य यः अकारः आसीत् कतर इत्यत्र रेफात् परतः विद्यमानः अ, तस्य तु लोपः जातः खलु। एवं खलु, तदेव खलु उच्यते यत्तु ह्रस्वान्तं तन्नाङ्गम्। अग्रे कथयति रेफात् अकारस्य सुस्थानिकात्, रेफात् अकारस्य नाम कतर इत्यत्र रेफात् परतः यः अकारः वर्तते सुस्थानिकात् नाम सुस्थानी वर्तते यस्य अदृडादेशावयवत्वेन, नाम सुप्रत्ययस्य स्थाने खलु अदृडादेशः जातः वर्तते। अतः कतरद् इत्यत्र निष्पन्ने रूपे रेफात् परतः यः अकारः दृश्यते सः तु अदृडादेशावयवभूतः वर्तते। नाम अदृडादेशः यः कृतः तस्य अवयवभूतः एषः अकारः वर्तते। कथयति प्रत्ययावयवतया, नाम प्रत्ययस्य एव सः अवयवरूपः वर्तते। प्रकृतिभागानन्तर्भावात्, नाम प्रकृतिभागे तस्य अनन्तर्भावः वर्तते, प्रकृतौ तस्य अन्तर्भावः नास्ति इत्यर्थः। प्रकृतौ तद् नान्तर्भवति इति। एवं खलु। अत्र अतीव सूक्ष्मदृष्टिः अपेक्षिता अस्ति, तदा एव स्पष्टः विचारः भविष्यति। पुनः सरलतया कथयामि। हे कतरत् इत्यत्र सुस्थाने अदृडादेशः खलु कृतः, तर्हि तस्य दकारस्यापि लोपः कथं न भवेत्। सु इति सम्बुद्धिः, तस्य स्थाने अदृडादेशः, तस्य अदिति अवशिष्यते। एवं खलु। तस्य स्थानेपि अदृडादेशः कुतः न स्यात्, भवेदेव खलु। क्षन्तव्यं, तस्य सुस्थाने अदृडादेशः भवति, अद् इति लभ्यते, तस्य अद् इत्यस्य दकारस्यापि लोपः कुतः न स्यात्, ह्रस्वात् परतः वर्तते खलु सः। सत्यं ह्रस्वात् परतः वर्तते, परन्तु ह्रस्वः कीदृशः अपेक्षितः, कस्यचित् अङ्गस्य अन्ते अपेक्षितः। कतरद् इत्यत्र रेफात् परतः यः ह्रस्वः सः किं कस्यचित् अङ्गस्य अन्ते अस्ति वा, न खलु। अङ्गं तु किम् आसीत्, कतर, तस्मात् सुप्रत्ययः, तस्य अदडादेशानन्तरं कतर इत्यत्र रेफोत्तरवर्तिनः अकारस्य लोपः खलु कृतः, वा न वा। ततः कतर् अद् कतरद् इति सिद्धं, वा न वा। इदानीम् अत्र यः अकारः लब्धः श्रूयमाणः वर्तते, नाम यस्मात् परतः दकारः अस्ति, यस्मात् अकारात् परतः, सः अकारः कतरशब्दस्य नास्ति, सः तु अद् इति प्रत्ययस्य अकारः वर्तते। कतर इति शब्दस्य यद् अङ्गम् अस्ति, यस्मात् प्रत्ययः विधीयते, तद् यद् अङ्गम् अस्ति कतर इति, तस्य यः अकारः सः तु लुप्तः।
डित्तु सामर्थ्यादवस्याविटेर्लोपः, तस्य तु लोपः कृतः, सः तु अधुना नास्ति खलु। तस्य लोपः जातः वर्तते इति कृत्वा अधुना कीदृशात् अङ्गात् परतः अयम् अद् वर्तते इति चेत् रेफान्तात् अङ्गात् परतः अद् वर्तते। कत् ऋ इति, एवं खलु। अधुना तस्य अङ्गस्य अदन्तत्वं नास्ति, अतः कृत्वा तस्मात् परतः इदानीं हल् न भवति। कतरद् इति निष्पन्ने रूपे यस्मात् परतः हल् दृश्यते दकारः, यस्मात् ह्रस्वात् परतः दृश्यते, सः ह्रस्वः न अङ्गम्, सः तु प्रत्ययस्य एव अकारः वर्तते। अद् इति प्रत्ययस्य स्थाने आगतः आदेशो अपि प्रत्ययः एव, एवं खलु। प्रत्ययधर्मः तस्मिन् अस्ति, अतः स्थानिवद्भावेन। अतः इदं प्रयोजनं वर्तते कस्य? सम्बुद्ध्या क्षिप्तस्य अङ्गस्य एङ्-ह्रस्वाभ्यां सह विशेषणस्य। यदा एङन्तात् ह्रस्वान्तात् अङ्गात् इति कथयामः, तदा हे कतरत्कुल इत्यत्र कतरत् इत्यत्र विद्यमानस्य तकारस्य लोपः न भवति इति कश्चन विशिष्टः विचारः अत्र कृतः ग्रन्थकारेण। समीचीनम्। ततः अग्रे कथयति, नन्विह हलग्रहणानुवृत्तिर्व्यर्था। इतः अग्रे कश्चन भिन्नः विचारः आरब्धः वर्तते, भिन्नः कश्चन पक्षः आरब्धः वर्तते। मूले यदुक्तं किं, सम्बुद्ध्या क्षिप्तस्य अङ्गस्य एङ्-ह्रस्वाभ्यां विशेषणात् नेह हे कतरत्कुलेति, सः विचारः सम्पन्नः। हे राम इत्यस्य रूपसिद्धिः अपि अस्माभिः पूर्वं कृतैव। नाम ह्रस्वात् परतः अत्र सम्बुद्धिः वर्तते सु, तस्य च स इति अवशिष्टं भवति, अतः तस्य स इत्यस्य लोपः भवति, हे राम इत्येव अवशिष्यते इत्यपि अस्माभिः पूर्वं दृष्टम्, एवं खलु। द्विवचने हे रामौ हे रामाः इत्यादीनि रूपाणि भवन्ति। यथा प्रथमापुरुषस्य प्रथमायाः विभक्तेः द्विवचने बहुवचने च रूपाणि भवन्ति, तद्वदेव अत्रापि भवन्ति। नास्ति भेदः, नास्ति व्यत्यासः कश्चन अपि तत्र। समीचीनम्। ततः मूलस्थः विचारः सम्पन्नः, परन्तु अग्रे नाम हे राम हे रामौ हे रामाः एतावत्पर्यन्तः विचारः सम्पन्नः। प्रत्युदाहरणं तु अग्रे द्रष्टव्यं वर्तते। अन्ये च विचाराः, अन्यानि च उदाहरणानि, एङन्तात् लोपस्य च उदाहरणानि अग्रे द्रष्टव्यानि वर्तन्ते, एवं खलु। अग्रे कथयति, ननु इह हलग्रहणानुवृत्तिर्व्यर्था, एवं खलु। कस्मात् हल् अत्र अनुवर्तते इति स्मरन्ति वा? हल्याभ्यो दीर्घात् सुतिस्पृक्तं हल् इत्यस्मात् सूत्रात् हल् इति अनुवर्तते। समीचीनम्। कथयति, नन्विह हल् ग्रहणानुवृत्तिर्व्यर्था, नाम हल् इत्यस्य अनुवृत्तिः व्यर्था अस्ति। तर्हि हल् इत्यस्य अनुवर्तनं यदि न स्वीक्रियेत तर्हि सूत्रार्थः कथं स्यात् तदग्रे कथयति, एङन्तात् ह्रस्वान्तात् च अङ्गात् परस्य सम्बुद्धेः लोपः स्यात् इत्येव व्याख्यायताम्, एवं खलु। सम्बुद्धिः नाम कस्य संज्ञा वर्तते? सु इति प्रत्ययस्य खलु संज्ञा वर्तते। तर्हि सम्बुद्धेः लोपः भवति इत्येतावदेव कथयामः चेत् पर्याप्तं न भवति वा? पर्याप्तं खलु स्यात्। यतः सम्बुद्धिः नाम सुप्रत्ययः, तावदेव। सम्बुद्धेः हल् यः तस्य लोपः भवति, एतावद् वक्तव्यं वा? का अपेक्षा? तच्च वक्तुं हल्याभ्यो दीर्घात् सुतिस्पृक्तं हल् इत्यादिना इत्यस्मात् सूत्रात्
हलः अनुवर्तनं कर्तव्यम् इति सर्वमपेक्षितं वा? न खलु। तदुच्यते एङन्तात् ह्रस्वान्ताच्च परस्य सम्बुद्धेर्लोपः स्यात् इत्येव व्याख्यायताम्। नाम एवमेव व्याख्यानं करोतु। सम्बुद्धेः हलः लोपः स्यात् एतावद् व्याख्यानं कर्तुं का वा अपेक्षा? एवं खलु इति एकः विषयः उच्यते। अपरः पक्षः पुनः अनुक्षणमेव उपस्थाप्यते। कः? अग्रे कथयति, अस्तु वा हलनुवृत्तिः। नाम हलः अनुवर्तनं भवतु, अथवा कथयति तथापि एङन्तात् ह्रस्वान्ताच्च अङ्गात् परा या सम्बुद्धिः तदवयवः हल्लुप्यते इति कुतो न व्याख्यायते इति। पूर्वमुक्तवान् खलु नाम हलः अनुवर्तनं न भवतु, तर्हि सूत्रार्थः कथं भविष्यति? एङन्तात् ह्रस्वान्ताच्च परस्य सम्बुद्धेः लोपः स्यात् इति खलु। परन्तु पक्षान्तरे एव किं कथयति? हल अनुवृत्तिः तर्हि भवतु खलु। तथापि कथयति एङन्तात् ह्रस्वान्ताच्च परा या सम्बुद्धिः तदवयवः हल्लुप्यते इति कुतो न व्याख्यायते? एतादृशसूत्रार्थकरणेपि कश्चन भेदः अस्ति खलु। मूले पश्यन्तु किमुक्तं। मूले कः सूत्रार्थः कृतः वर्तते? एङन्तात् ह्रस्वान्ताच्च अङ्गात् हल्लुप्यते सम्बुद्धेः चेत्, नाम सः हल् यदि सम्बुद्धेः अस्ति तर्हि। इदानीं हलः अनुवृत्तौ पुनः विशिष्टः सूत्रार्थः कश्चन क्रियमाणः अस्ति। पश्यन्तु किं कथयति? एङन्तात् ह्रस्वान्तात् परा या सम्बुद्धिः तदवयवः हल्लुप्यते इति कुतो न व्याख्यायते? नाम एवम् एतादृशं व्याख्यानम् अथवा एतादृशः सूत्रार्थः कुतो न क्रियते भोः? तथापि खलु वक्तुं शक्यते इति चेत् कथयति, एवं सति हे ज्ञानेति न सिद्ध्येत्। एवं खलु। नाम एवं रीत्या यदि सूत्रार्थः कृतः तर्हि हे ज्ञान इत्यस्य रूपसिद्धिः न स्यात्। इदानीं कथं न स्यात्? हे ज्ञान इति नपुंसकलिङ्गे विद्यमानस्य अकारान्तस्य सिद्धिः कुतः न स्यात्? तत्र किं प्रयोजनं? काः बाधाः इति चेत् अग्रे कथयति, तदिदम् अजन्तपुल्लिङ्गाधिकारे ज्ञानशब्दप्रक्रियावसरे मूले एव स्पष्टी भविष्यति। अजन्तनपुंसकलिङ्गाधिकारे अग्रे ज्ञानशब्दविषयस्य रूपाणि वक्ष्यन्ते, तत्र प्रक्रिया वक्ष्यते। तत्र मूले एव अयं विषयः व्याख्यात्रा स्पष्टीकरिष्यते। नाम अत्र हलः अनुवर्तनं ग्राह्यं वा न वा ग्राह्यम्? एङन्तात् ह्रस्वान्ताच्च अङ्गात् परस्य सम्बुद्धेः लोपः स्यात् एवं रीत्या व्याख्येयम्, अथवा एङन्तात् एङन्तात् ह्रस्वान्ताच्च अङ्गात् परा या सम्बुद्धिः तदवयवः हल्लुप्यते इति वा व्याख्यातव्यम्। कीदृशं व्याख्यानम् अस्य सूत्रस्य कर्तव्यम् इति क्व अजन्तनपुंसकलिङ्गाधिकारे अग्रे ज्ञानशब्दस्य पठनवेलायां स्पष्टी भविष्यति। तत्र हे ज्ञान इति रूपं यदा वयं साधयिष्यामः तदा सम्यक्। तर्हि विशेषेण अयं विचारः तत्रैव अग्रे भविष्यति इति कृत्वा वयमपि तत्रैव द्रक्ष्यामः। सद्यः अस्य विचारस्य अत्र तर्हि अग्रिमं प्रकरणं प्रविश्य प्रवेशं न कुर्मः। यथाक्रमम् अयं विचारः उपस्थितः भविष्यति तदा एव एतस्य विचारस्यापि स्पष्टता अस्माभिः करिष्यते। आम्, अधुना एकं कार्यं तु वयं कर्तुं शक्नुमः। ये प्रथमतया एतम् अथवा एतादृशान् विचारान् सन्ति शृण्वन्तः, किं कार्यम् इति चेत् तत्र भवन्तः हलन्तपुल्लिङ्गाधिकारप्रकरणे प्रथममेव सूत्रम् आद्येव पृष्ठे
अयं विचारः तत्र भवति। पादटिप्पणीम् एकां विलिख्य आगच्छन्तु। का पादटिप्पणी? अर्थात् तत्र एङ् सम्बुद्धेः इत्यत्र व्याख्यायाम् उक्तः विचारः अत्र स्पष्टीभविष्यति। अतः तत्र एकवारं भवद्भिः पठित्वा पुनः अत्र आगत्य यदा चिन्तनं करिष्यते विषयः पूर्णतया स्पष्टः भविष्यति। अथवा तत्रत्यस्य विचारस्य अवगमनाय एतावान् विचारः यः अत्र पठितः एतावता श्रुतो वा तस्य अपेक्षा भविष्यति। अतः तत्समये पौर्वापर्यसम्बन्धः सुदृढः स्थितः भवतु बुद्धौ इति कृत्वा भवन्तः तत्र पादटिप्पणीम् कृत्वा किञ्चित् लिखन्ति यदि भवताम् अग्रे सौकर्यं भविष्यति। समीचीनम्। अस्तु, तर्हि विस्तरेण प्रकृते अत्रापि नोक्तं ज्ञानशब्दनिरूपणावसरे वक्ष्यते इत्युक्तमेव, अतः वयमपि तत्रैव द्रक्ष्यामः। समीचीनं। ततः अग्रे विचारः क्रियते। कथयति व्याख्याता हे हरे हे विष्णु इति। तत्र ततः पूर्वं मूले यदि भवन्तः पश्यन्ति हे राम इति रूपं तु साधितं। हे राम इत्यस्मात् सुप्रत्ययः भवति, स इति अवशिष्यते। अतः एङ् इत्यनेन सूत्रेण तस्य लोपः भवति, सु इत्यस्य हे राम इत्येव अवशिष्यते। सम्यक् इदम् अवगतं। हे रामौ प्रथमायाः विभक्तेः द्विवचने यथा रामौ इति रूपं साधितं तद्वदेव अत्र नास्ति प्रक्रियाभेदः। हे रामाः इत्यत्रापि प्रथमाविभक्तेः एकवचने तत्र यथा रामाः इति रूपं साधितं तद्वत् प्रकृतेपि रामाः इत्यस्य रूपस्य सिद्धिर्भवति, नास्ति तत्र कश्चन अपि अन्यः विशेषः। समीचीनम्। अग्रे इदानीं पश्यन्तु। मूले पृच्छति किम्? एङ् ग्रहणं किम्? नाम सूत्रे एङ् ग्रहणं किमर्थम् उक्तं वर्तते? एङ् ह्रस्वात् सम्बुद्धेः इति वयं जानीमः। एङन्तादपि तत्र विद्यमानस्य सम्बुद्धेः अथवा सम्बुद्धिसंज्ञकस्य सु इत्यस्य लोपः स्यात्। तदर्थं तत्र एङ् ग्रहणं कर्तव्यम् इति। सम्यक्। तत्र उदाहरणानि आदौ प्रस्तौति। किम्? हे हरे हे विष्णु आदौ उदाहरणानि साधयामः। ततः परं तत्र सैद्धान्तिकं विचारमत्र इतोपि श्रोष्यामः। किं कथयति पश्यन्तु। हरिशब्दात् विष्णुशब्दात् च सम्बुद्धिः सुः इति कथयति। हरिशब्दः वर्तते इकारान्तः, विष्णुशब्दः वर्तते उकारान्तः, तस्मात् सम्बुद्धिसंज्ञकः प्रत्ययः कः? सुप्रत्ययः भवति। एवं किल? अग्रे कथयति ह्रस्वस्य गुणः इति गुणः। नाम रूपद्वयमपि युगपदादाय भवद्भिः सिद्धिः तत्र लेखनीया। हरिशब्दः विष्णुशब्दः, हरिविष्णु इति आभ्यां शब्दाभ्यां तत्र सुप्रत्ययः कः? सः सम्बुद्धौ विद्यमानः, नाम सम्बुद्धिसंज्ञकः सः सुप्रत्ययः। एवं खलु? अतः हरिविष्णु सु। अग्रे कथयति ह्रस्वस्य गुणः इत्यनेन गुणः भवति। एवं खलु? नाम तत्र ह्रस्वस्य गुणः इत्यस्य सूत्रस्य अर्थः अत्र ईषत् चर्च्यते, तर्हि विषयः इतोपि स्पष्टतां गच्छति। ह्रस्वस्य गुणः इति कथयति ह्रस्वान्तस्य अङ्गस्य गुणः भवति कदा? सम्बुद्धौ परतः, नाम सम्बुद्धिः यदा परतः भवति इति। तर्हि प्रकृते सम्बुद्धिसंज्ञकः सुप्रत्ययः परतः अस्ति एव।
हरिसु विष्णुसु इत्यत्र अतः ह्रस्वान्तम् अङ्गं हरि अस्ति, विष्णु इत्यत्र विष्णु इति अस्ति, अतः द्वयोः गुणः भवति। अर्थात् उभयत्रापि तत्र हरि इत्यत्र विद्यमानः इकारः तस्य स्थानसाम्यात् ए इति गुणवर्णः आगच्छति। विष्णु इत्यत्र यः वर्तते उकारः तस्य स्थानसाम्यात् ओ इति आगच्छति। एवं खलु वा न वा? तर्हि कथयति तदेव ह्रस्वस्य गुणः इति गुणः। तर्हि हे हरे स, हे विष्णो स इति स्थिते इति कथयति। नाम एषा स्थितिः तत्र अस्माकं सविधे उपलब्धा भवति। सम्यक् कथयति ह्रस्वात् परत्वाभावात् सुलोपो न स्यात्, अतः एङ् ग्रहणम् इत्यर्थः। नाम प्रकृते एकारात् परतः वर्तते कः? सु सम्बुद्धिसंज्ञकः। अपि च ओकारात् परतः वर्तते कः? सु सम्बुद्धिसंज्ञकः। ह्रस्वात् परतः नास्ति। एकारात् ओकारात् च एव परतः वर्तते। स च एकारः अथवा सः ओकारः कीदृशः भवति? सः तु दीर्घः खलु भवति, तस्य ह्रस्वभेदः एव न कोऽपि भवति। अतः ह्रस्वात् परतः एषा सम्बुद्धिः यत्र लभ्यते। अतः सूत्रे सूत्रे ह्रस्वात् सम्बुद्धेः इत्येतावदेव यदि कथयामः तर्हि अत्र सोः लोपः न भविष्यति। अतः अस्मात् एकारात् ओकारात् चापि परस्य विद्यमानस्य सोः लोपः यथा स्यात् तदर्थं सूत्रे एङः इति वक्तव्यम्। वयं पश्यामः हरेस् विष्णोस् इति अवस्थायाम् उभयत्रापि एङात् परतः एङ् प्रत्याहारस्थात् वर्णात् परतः भवति एषः सु, अतः तस्य लोपः भवति। अत एव च अत्र एङ् ग्रहणं कृतं वर्तते। यत् एङन्तात् परतः विद्यमानस्यापि सोर्लोपः भवतु इति। एवं खलु? अतः हे हरे, हे विष्णु इति एवं रीत्या इदं रूपद्वयम् अत्र सिद्धं भवति। सम्यक् एतदर्थम् एङ् ग्रहणं कृतं। मूले पृष्टवान् खलु एङ् ग्रहणं किं नाम एङ् ग्रहणं कुतः क्रियते तदेतदर्थं क्रियते। तत्र कश्चन पूर्वपक्षः अग्रे पुनः उपस्थाप्यमानः वर्तते। कोऽसौ पूर्वपक्षः इति चेत् तत्र कथयति। किं कथयति पश्यन्तु। ननु गुणात् पूर्वं हे हरिस्, हे विष्णुस् इत्यस्यामेव दशायां ह्रस्वात् परत्वादेव सुलोपसम्भवात् एङ् ग्रहणं व्यर्थम् इत्यत आह। एवं खलु? किं भोः, हरिशब्दः इत्यत्र ह्रस्वः इकारः एव खलु वर्तते। विष्णुशब्दः इत्यत्रापि ह्रस्वः एव खलु कश्चन वर्तते स्वरः, स च उकारः। एवं खलु? अतः ह्रस्वात् परतः नाम गुणात् पूर्वमेव ह्रस्वात् नाम हरि विष्णु इत्यत्र गुणविधानात् प्रागेव ह्रस्वात् हरि इत्यस्मात् अथवा विष्णु इत्यस्मात् सोर्लोपः स्यात् खलु। अतः एङ् ग्रहणं न कर्तव्यं, व्यर्थं खलु एङ् ग्रहणम्। अतः एतादृशपूर्वपक्षे उपस्थिते कथयति अत्रेति। मूले पश्यन्तु, मूले किमुक्तम्? अत्र हि परत्वानित्यत्वात् सम्बुद्धिगुणे कृते ह्रस्वत्वात् परत्वं नास्ति। नाम ह्रस्वात् परत्वं कस्य नास्ति? हलः नास्ति अथवा सम्बुद्धेः नास्ति इति वा तत्र वक्तव्यम्। सम्यक्। इदानीं तद् व्याख्यातारं पश्यन्तु। सम्बुद्धिलोपापेक्षया अयं गुणः परः। षष्ठाध्यायस्य प्रथमपादस्य सप्तमाधिक नैव षष्ठाध्यायस्य प्रथमपादस्य नवषष्टितमं सूत्रं भवति। किम्? एङ् ह्रस्वात् सम्बुद्धेः इति। तदपेक्षया यः गुणः वर्तते, कः? ह्रस्वस्य गुणः इति, सः परः भवति। स
सः तु सप्तमाध्यायस्य तृतीयपादस्य 800-शततमं सूत्रं भवति। एवं खलु? तदेव कथयति सम्बुद्धिलोपापेक्षया अयं गुणः परः नित्यश्च इति। परोऽपि वर्तते नित्योऽपि वर्तते। कृताकृतप्रसङ्गी यः नित्यः, अष्टाध्याय्यां परतः यस्य क्रमः वर्तते, परतः यत् शास्त्रं विद्यमानं वर्तते, तस्य परत्वं भवति इति वयं जानीमः। अतः पूर्वपरावरनित्यान्तरङ्गापवादानाम् इत्यनेन सूत्रेण प्रकृते ह्रस्वस्य गुणः इत्यस्य पूर्वमेव प्रवृत्तिः भवति। तदेव अत्र कथयन् अस्ति, अयं गुणः परः नित्यश्च इति। एवं खलु? अकृतेऽपि सम्बुद्धिलोपे तत्प्रवृत्तेः इति। नाम सम्बुद्धिलोपः कृतः चेदपि सः गुणः प्रवर्तते, न क्रियते चेदपि सः गुणः प्रवर्तते एव। अतः नित्यता अपि अस्य गुणस्य वर्तते। अयं गुणः नित्योऽपि वर्तते। नित्यशास्त्रञ्च बलवत्तं भजते, अपि च परोऽपि अयं वर्तते। परोऽपि वर्तते, नित्योऽपि वर्तते। उभयथापि अस्य बलवत्ता वर्तते। कस्य? गुणविधायकस्य शास्त्रस्य, ह्रस्वस्य गुणः इत्यस्य। अतः तस्य आदौ प्रवृत्तिः भवति। तदेव अग्रे कथयति, कृतेऽपि सम्बुद्धिलोपे। पूर्वं कथयति अकृतेऽपि सम्बुद्धिलोपे तत्प्रवृत्तेः, कृतेऽपि सम्बुद्धिलोपे प्रत्ययलक्षणमाश्रित्य तत्प्रवृत्तेः। नाम सम्बुद्धिलोपः कृतः चेदपि प्रत्ययलक्षणमाश्रित्य सः गुणः प्रवर्तते एव। सम्यक्। अतः कथयति, किं कथयति पश्यन्तु। अतः सम्बुद्धिलोपात् प्रागेव, नाम सम्बुद्धेः तत्र लोपः आदौ न भवति। परत्वात् नित्यत्वात् आदौ गुणः एव भवति। तदेव कथयति, सम्बुद्धिलोपात् प्रागेव ह्रस्वस्य गुणे कृते, नाम यः ह्रस्वः वर्तते तस्य गुणः भवति गुणे कृते सति ह्रस्वात् परत्वाभावात्, नाम ह्रस्वात् परत्वम् अस्य नास्ति। कस्य? सु इति प्रत्ययस्य। सोर्लोपः न स्यात्। नाम तर्हि तु सोः लोपः एव न स्यात्। सोः लोपः यदि न स्यात् तर्हि किं कर्तव्यं? तर्हि अतः एव सूत्रे एङ्ग्रहणं कर्तव्यम्। अतः विचिन्त्य एव सूत्रकारेण तत्र एङ्ग्रहणं प्रकृते कृतं वर्तते। तर्हि पश्यन्तु, आचार्यस्य एतादृशः सर्वविधोऽपि व्यवहारः अस्माकं कृते इदं ज्ञापयति किम्? परनित्यान्तरङ्गापवादानाम् उत्तरोत्तरं बलीयः इति। एङ्ग्रहणम् अत्र ज्ञापकं भवति। अन्यथा नित्यत्वात् तत्र नैव, अन्यथा तत्र एङ्ग्रहणस्य अपेक्षा एव न स्यात्। ह्रस्वात् परतः विद्यमानस्यैव सम्बुद्धिसंज्ञकस्य सुप्रत्ययस्य लोपः खलु स्यात्। परन्तु तथा तु न भवति। तथा यदि न भवति तर्हि प्रकृते एङ्ग्रहणं कर्तव्यमेव। अतः आचार्यस्य एतादृशः एव बहुविधः व्यवहारः तत्र ज्ञापकः भवति। नाम तदेव पूर्वपरनित्यान्तरङ्गापवादानाम् इत्यादि व्यवहारः। अतः यतः बह्व्यः परिभाषाः अस्माभिः तस्य व्यवहारं दृष्ट्वैव ज्ञाप्यन्ते, तस्य व्यवहारं दृष्ट्वैव तत्र अस्माभिः अवलोक्यन्ते। एवं खलु? अतः एङ्ग्रहणम् अत्र कृतमस्ति भोः इति कथयति व्याख्याता। मूले च अयमेव विषयः उक्तः। किम्? अत्र हि परत्वान्नित्यत्वाच्च सम्बुद्धिगुणे कृते ह्रस्वात् परं नास्ति, ह्रस्वात् परत्वं नास्ति। कस्य? सम्बुद्धेः अथवा सम्बुद्धेः अवयवभूतस्य हलः वा सम्बुद्धेः, तस्य नाम ह्रस्वात् परत्वं नास्ति। अतः एङ् इति वक्तव्यः एव। अतः एव हे हरे हे विष्णु इत्यादिषु सम्बुद्धेः लोपः भवति। सम्यक्। इति एतावान् विशेषः एतत् सूत्रगतः भवति। इदं सूत्रम् अद्य अत्रैव उपसंह्रियते, मङ्गलं क्रियते। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च अस्माकं क्रमे
अजन्तपुल्लिङ्गप्रकरणस्यास्य एषः 13 पाठः सम्पन्नताम् अगात्। नमः सर्वेभ्यः श्रोतृभ्यः।